दावान् वर्ष्मान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनं आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति अग्निर्वा अपामायनं आयतनवान् भवति। परमेश्वराय नमः। ओम भूतनाथाय नमः। ओम भक्तभीष्टप्रदाय नमः। ओम कवचायिने नमः। ओम कविते नमः। ओम कुमाराय नमः। ओम क्लेशनाय नमः। ओम शायाय नमः। ओम सैन्याय नमः। ओम भक्त अस्ताय नमः। ओम शूलिन्ने नमः। ओम कपालिने नमः। ओम वेणुनाथाय नमः। ओम गम्बाय नमः। ओम गिरिटाय नमः। ओम वीरनिलाय नमः। ओम वीरेन्द्रवन्दिताय नमः। ओम विश्वरूपाय नमः। ओम रुद्राय नमः। ओम दीर्घनशनाय नमः। महामहूडाय नमः। ओम चतुर्भुजाय नमः। ओम जटाधराय नमः। ओम अष्टसिद्धिप्रदायकाय नमः। महारूपिण्ये नमः। कालरूपिण्ये नमः। शक्तिधराय नमः। ओम हरिहरासुताय नमः। ओम पूर्णपुष्कले समेताय नमः। ओम श्रीमन्महा अय्यप्प महास्वामी देवताय नमः। अष्टोत्तर शतनामावली पूजा समाप्तः। अय्यप्प स्वामिये।